चतुर्थस्कन्धः अथ नवमोऽध्यायः फ्रम् श्लोक 19। श्रीभगवानुवाच वेदाहं ते व्यवसितम् हृदि राजन्यबालक तत्प्रयच्छामि भद्रं ते दुरापम् अपि सुव्रत नान्यैरधिष्ठितं भद्र यद्भ्रादिष्टु ध्रुवक्षितिः यत्र ग्रहक्षताराणाम् ज्योतिषां चक्रमाहितम् मेढ्यां गोचक्रवत्सानु परस्तात् कल्पवासिनाम् धर्मोऽग्निः कश्यपः शुक्रः मुनयो एव नौकसः तरन्ति दक्षिणीकृत्य रमन्तो यत्सतारकाः प्रस्थितेतु वनं पित्रा तत्त्वागां धर्म संश्रयः तत्त्रिंशद्वर्षसाहस्रम् रक्षिता त्वद्भ्रातर्युत्तमे नष्टे प्रयायां तु तन्मनः अन्वेषन्ति वनं माता रावाग्निं स प्रवेक्ष्यति त्वद्भ्रातर्युत्तमे नष्टे
यज्ञहृदयम् यज्ञैः पुष्कलदक्षिणैः उक्त्वा च इहेषितः सत्या उक्त्वा च इहाशिषः सत्या ते मां संस्मरिष्यसि ततो गन्तासि मत्स्थानम् सर्वलोकनमस्कृतम् उपरिष्टाद् ऋषिभ्यस्त्वम् यतो न वर्तते गतः मैत्रेय उवाच इत्यर्चितस्य भगवान् अतिदिश्यात्मनः पदम् बालस्य पश्यतो धाम त्वम् अगात् गरुडध्वजः कोऽपि सङ्कल्पजं विष्णोः पादसेव उपसादितम् प्राप्य सङ्कल्पनिर्वाणम् नातिप्रीतोऽभ्यगात् पुरम् विदुर उवाच सुदुर्लभं यत्परमं पदं हरेः पदं हरेः विसर्गम् निर्वाटे मायाविनस्तच्छरणार्चनार्जितम् लब्ध्वाप्य सिद्धार्थमिवैकजन्मना कथं स्वम् आत्मानमनन्यदार्थवित् मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैः हृदि विद्धस्तु
तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिम् तस्मात् तापम् उपेयिवान् ध्रुव उवाच समाधिनानैकभवेन यत्पदम् विदुषनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयोः छायामुपेत्यापगतः पृथङ्मतिः अहो बत ममानाप्यम् अन्धभाग्यस्य वश्यत भवच्छिदः पादमूलम् गत्वा याचे यदन्तवत् मतिर्विदूषिता देवैः पतद्भिः असहिष्णुभिः यो नारदवचस्तथ्यम् नाग्राहिषमसत्तमः दैवी मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक् तप्ये द्वितीयेऽप्य सति भ्रातृभ्रातृव्यहृद्रुजा मयेतत् प्रार्थितं व्यर्थम् चित्तेव गतायुषी प्रसाद्य जगदात्मानम् तपसा दुष्प्रसादनम् भवच्चिदमयाचेऽहम् भवं भाग्यविवर्जितः
स्वराज्यमध्यात् मानो मे दीक्षितो बत ईश्वरात् क्षीणपुण्येन फलीकाराणि बादनः मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयोः न वै मुकुन्दस्य पदारविन्दयोः रजोजुजस्तात भवादृशा जनाः वाञ्छन्ति तद्धास्यमृतेऽर्थमत्मनः यदृच्छया लब्धमनः समृद्धयः आकर्ण्यात्मजमायान्तम् संपरेत्य यथा गतम् राजानः श्रद्धते भद्रम् अभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षेः हर्षवेगेन धर्षितः वार्ताहर्तुरतिः प्रीतः हारं प्रादान् महाधनम् तदश्वं रथमारुह्य कार्तस्वर परिष्कृतम् ब्राह्मणैः कुलवृद्धैश्च पर्यस्तोमत्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरातूर्णम्
आत्मजाभीक्षणोत्सुकः सुनीतिस्तुरिचिश्चास्य महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजग्वतुः तं दृष्ट्वा उपवनाभ्यास आयान्तं तरसारथात् अवरुह्य नृपस्तूर्णम् आसाद्य प्रेम विह्वलः श्री हरये नमः।